ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरौ नत्वा श्रीभारती विद्यारण्यमुनीश्वरौ अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पंचदशीं कैवल्यपदसिद्धये। पञ्चदशी नाम अस्य ग्रन्थस्य चतुर्थप्रकरणं द्वैतविवेकप्रकरणम्। द्वैतविवेकप्रकरणस्य समाप्तिः गतवर्गे अभवत्। अद्य अस्य प्रकरणस्य सारं दृष्ट्वा अग्रिमकक्षायां पञ्चमप्रकरणं महावाक्यप्रकरणं वाक्यस्य प्रकरणस्य पठनम् अध्ययनं कुर्मः।
अस्य प्रकरणस्य नाम द्वैतविवेकप्रकरणम् चतुर्थविवेकप्रकरणम्। अस्मिन् प्रकरणे उक्तं भवति यत् ईश्वरः अस्य द्वैतप्रपञ्चस्य कारणम्। ईश्वरः द्वैतप्रपञ्चस्य जगतः कारणमिति सर्वेषु शास्त्रेषु उक्तः। अस्मिन् प्रकरणे आचार्येण ग्रन्थकारेण उक्तम् अस्ति जीवः अपि कारणं भवति इति। अतः द्वैतं द्विविधं भवति। ईश्वर निर्मितं द्वैतं, जीव निर्मितं द्वैतम् इति। ईश्वर निर्मितं द्वैतं द्वैतम् इदं जगत् तत्तु केनापि त्यक्तुं न शक्यते, किन्तु जीवनिर्मितं द्वैतम् एव त्यक्तुं शक्यते ज्ञानेन। किञ्च ईश्वर सृष्टद्वैतं बन्धकारणं न भवति, जीवसृष्टं द्वैतमेव बन्धकारणम्। अतः जीवसृष्टद्वैतस्य त्यागः सम्भवति, न तु ईश्वरसृष्टद्वैतस्य। जीवसृष्टद्वैतमेव बन्धकारणम्। अतः जीवसृष्टद्वैतत्यागेन संसारबन्धात् निवृत्तिः भवति इति आचार्यः अस्मिन् प्रकरणे प्रतिपादयति। अस्य प्रकरणस्य प्रथम श्लोकः ग्रन्थस्य प्रकरणस्य परिचयात्मक श्लोकः। परिचयं कृत्वा द्वितीय श्लोकात् आरभ्य त्रयोदश श्लोकपर्यन्तम् ईश्वर सृष्ट द्वैतस्य चर्चा क्रियते। अनन्तरं चतुर्दशतम श्लोकात् आरभ्य 39 श्लोकपर्यन्तं जीवसृष्ट द्वैतम्। 32 श्लोकात् आरभ्य 37 श्लोकपर्यन्तं संसारस्य हेतुः कारणम् उक्तमस्ति। 38 श्लोकात् आरभ्य अन्तिमश्लोकपर्यन्तं जीवसृष्ट द्वैतं जीवसृष्टद्वैत त्यागः कीदृशं भवति, कथं त्यागः, कथं त्यजनीयम् इति सर्वम् उक्तमस्ति। आरम्भश्लोके आचार्येण उक्तमस्ति ईश्वरेण जीवेन च सृष्टं द्वैतं विच्यते। कथं विवेकेन? यदि विवेकेन विविच्यते तर्हि जीवेन यत् सृज्यते तत् तस्य हानिः, तस्य त्यागः सम्भवति। जीवेन हेयः बन्धः स्फुटी भवेत्। अस्य जगतः कारणं किम् इति जिज्ञासां कृत्वा ईश्वरस्तु मायावी, माया उपाधिकः ईश्वरः। तेन जीवानां कृते
प्रपञ्चं सृज्यते। तत् ईश्वरसृष्टद्वैतं। जीवेन अपि द्वैतं सृज्यते, अतः जीवसृष्टद्वैतम् ईश्वरसृष्टद्वैतम् इति द्वैतद्वयम् अस्ति। तस्य विवेचनं, तयोः विवेचनं कर्तव्यं। कृत्वा यत् बन्धकारणं भवति इति निश्चयं कृत्वा जीवसृष्टद्वैतमेव बन्धकारणम् इति बन्धकारणं ज्ञात्वा तत् त्यक्तुं शक्नोति। तदर्थमेव विवेकः क्रियते। द्वितीय श्लोके माया अस्ति ईश्वरः अस्ति, तयोः कः सम्बन्धः? मायां तु प्रकृतिं विद्यात्, मायिनं तु महेश्वरम् इति श्वेताश्वतर उपनिषदि उक्तम् अस्ति। माया प्रकृतिः भवति, मायी महेश्वरः। अतः सः ईश्वरः मायी सृजति। इदं द्वैतं, दृश्यमानं द्वैतं सृजति। सा माया कुत्र वर्तते? सा माया तु ब्रह्मणि एव वर्तते। माया ईश्वरा दीना माया। अतः माया सहितं ब्रह्म मायी महेश्वरः इति उच्यते। निरुपाधिक ब्रह्मणा जगत् सृष्टिः न संभवति। अतः माया सहितं ब्रह्म मायी इत्युक्ते ईश्वरः, तेन एव जगत् सृष्टिः संभवति। तृतीय श्लोके उक्तम् अस्ति, ऐतरेयोपनिषदि वाक्यानुसारेण इदम् इदम् इति इदं जगत् इदम् अग्रे आत्मा अभूत्, आत्मा वै अभूत्। सः ईक्षत, सः ईश्वरः। आत्मा वा इदम् एक एवाग्र आसीत्, नान्यत् किञ्चन मिषत्, स ईक्षत लोकानुसृजा इति स इमान् लोकान् असृजत इति उपनिषद्वाक्यम्। सृष्टेः पूर्वं कः आसीत्? ईश्वरः एव आसीत्, परमात्मा एव आसीत्। परमात्मानं विहाय अन्यत् कोऽपि वस्तु नास्ति। अतः परमात्मा ईश्वरः अचिन्तयत् अहं सृष्टिं कुर्यामिति सङ्कल्पं कृत्वा सर्वाणि वस्तूनि ईश्वरः असृजत्। तानि कानि इति पृच्छेत्, तत् उक्तम् अस्ति चतुर्थश्लोके। तत्र तैत्तिरीय उपनिषद्वाक्यानुसारं वाक्यस्य प्रमाणरूपेण उक्तम् अस्ति, तस्माद्वा यत्तस्मादात्मनः आकाशः सम्भूतः, आकाशाद् वायुः, वायोरग्निः, अग्निरापः, अद्भ्यः पृथिवी, पृथिव्या ओषधयः, ओषधिभ्योऽन्नम्, अन्नात् पुरुषः इति प्रपञ्चस्य क्रमः, उत्पत्तिक्रमः अत्र उक्तमस्ति। कं वायुः? तस्मात् एतस्मात् ब्रह्मणः, आत्मनः। कं वायु, अग्नि, जलः, जल, उर्वी, ओषधि, अन्नदेगाः क्रमात् भवन्ति इति उत्पत्तिक्रमः। अस्याम् उपनिषदि
ब्रह्मानन्दवल्ल्यां प्रथमवाक्यमस्ति सत्यं ज्ञानमनन्तं ब्रह्म। तत्तु तत्तु स्वरूपलक्षणं ब्रह्मणः स्वरूपलक्षणम् उक्त्वा ब्रह्मवेदाप्नोति परम् इति उक्त्वा अनन्तरं तटस्थलक्षणरूपेण सृष्टिक्रमः उक्तम् अस्ति। ब्रह्मणः एव आकाशादि आरभ्य देहपर्यन्तं सर्वाणि वस्तूनि उत्पद्यते इति। अहं बहुस्यामिति सो कामयत बहुस्यां प्रजा येति सतपोत्तप्यत सतपस्तप्त्वा इति। सृष्टेः पूर्वम् ईश्वरः परमात्मा एव आसीत्। सः अहमेव अनेकदा भवेयम् इति आलोचितवान्। आलोच्य इदं जगत् असृजत्। अहमिति युक्ते अत्र अस्मिन् श्लोके पञ्चमश्लोके बहुस्याम् अहम् एव बहुस्याम् अतः प्रजायेय इति कामतः इति कामः तपः कामतः कामेन इच्छापूर्वकं तपः कृतवान् ईश्वरः। इदं सर्वं जगत् असृजत्। इदम् अग्रे इत्युक्ते जगत् सृष्टेः पूर्वं किम् आसीत्? सदेव आसीत्। इदम् अग्रे सदेव आसीत्। अत्रापि छान्दोग्य उपनिषत् वाक्यमेव श्लोकरूपेण अत्र दत्तमस्ति। सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेति तत्तेजो असृजत। तेषां कल्पेषां भूतानां त्रीण्येव बीजानि भवन्ति अण्डजं जीवजम् उद्भिजम् इति। तस्य जगतः सृष्टेः पूर्वं ब्रह्म एव आसीत्। तस्य इच्छा अभवत् बहुस्यां प्रजायेय इति। अतः विविधान् पदार्थान् असृजत्। तेषु तेजः अप इत्युक्ते आपः पृथिवी अण्डजादीनि शरीराणि इत्यादयः भवन्ति इति सामगाः इति सामवेदीय उपनिषत् छान्दोग्य उपनिषत्। सामवेदी सामगाः छान्दोग्य सामवेदीय छान्दोग्य उपनिषत् ये पठन्ति ये अध्ययनं कुर्वन्ति ते सामवेदिनः वदन्ति कथं उत्पन्नं भवति एते सर्वे इति। यत् ब्रह्म कारणं भवति तस्मात् ब्रह्मणः सर्वाणि भूतानि भवन्ति। भूत्वा तयोः भेदः अस्ति वा इति सप्तमश्लोके उच्यते। तयोः कः भेदः? यथा सुदीप्तात् पावकात् विस्फुलिङ्गाः सहस्रशः प्रभवन्ते स्वरूपाः तथाक्षरात् विविधाः सौम्यभावाः प्रजायन्ते तत्र चैवाप्यन्ति इति मुण्डक उपनिषदि वर्तमानः श्लोकः प्रसिद्धः श्लोकः। तेन उक्तमस्ति अग्नेः यथा
अग्निकणाः प्रभवन्ति तद्वत् कूटस्थ ब्रह्मणः विविधाः चित् जडाः चित् अचिरात्मिकाः सर्वाः भावाः पदार्थाः उत्पद्यन्ते। ब्रह्मणः एव विविधाः पदार्थाः उत्पद्यन्ते। अतः ब्रह्म एव सर्वकारणम्। ब्रह्मणः एव यथा वह्नेः विस्फुलिङ्गाः भवन्ति जायन्ते तद्वत् विविधाः चिज्जडाः भावाः पदार्थाः ब्रह्मणः एव जायन्ते। इत्युक्ते ब्रह्म कारणं जगत् कारणम्। अनन्तरम् उक्तम् अस्ति जगत् अव्याकृतं पूर्वम् आसीत् अव्याकृतरूपेण अधुना नामरूपाभ्यां व्याक्रियत इति। इदं जगत् पूर्वं सृष्टेः पूर्वम् अव्याकृतं तद्धेदं तर्हि अव्याकृतमासीत् तन्नामरूपाभ्याम् एव व्याक्रियत असो नामायमिदं रूप इति। तदिदमप्येतर्हि नामरूपाभ्यामेव व्याक्रियते असो नायमिदं रूप इति। बृहदारण्यक उपनिषदि वाक्यमस्ति। तेन उक्तमस्ति इदं जगत् पूर्वं सृष्टेः पूर्वम् अव्याकृतं सृष्टेः प्राक् नामरूपात्मकम्। अतः पूर्वं कथम् आसीत् सूक्ष्मरूपेण इदं जगत् आसीत्। तस्याम् अवस्थायां नामरूपेण आस्ताम्। नामरूपाभ्यां दृश्याभ्यां नामरूपाभ्यां न नामरूपे न आस्ताम्। सृष्टिकाले एव नामरूपयोः प्रतीतिः भवति स्पष्टतया। सृष्टेः पूर्वं सूक्ष्मरूपेण वर्तते। सृष्टेः प्राक् नामरूपयोः सृष्टि इत्युक्ते नामरूपयोः व्याकरणम् एव सृष्टिः स्पष्टीकरणम्। नामरूपयोः व्याकरणं स्पष्टीकरणम् एव जगतः सृष्टिः इति। सृष्टेः प्राक् जगत् सूक्ष्मरूपेण वर्तते। सृष्टेः अनन्तरं नाम रूपात्मकं भवति। अतः पूर्वं सदैव आसीत् जगत् तु सूक्ष्मरूपेण वर्तते। अधुना इत्युक्ते सृष्टेः प्राक् व्याक्रियत नामरूपाभ्यां कथं दृश्याभ्यां द्रष्टुं योग्याभ्यां नामरूपाभ्याम् इदं जगत् नामरूपाभ्यां प्रकटितं भवति अभूत्। तत्र सृष्टि प्रकरणे अथर्वणश्रुत्या बृहदारण्यक उपनिषद तत्र सृष्टि प्रकरणस्य वर्णनं क्रियते। बृहदारण्यक उपनिषदि तत्र सृज्यमानाः पदार्थाः उच्यते। आत्मा एव इदम् अग्रे आसीत्
पुरुषविदः इति आरभ्य एवमेव तदिदं किंच मैथुनम् आपिपीलिकाभ्यः तत्सर्वम् असृजत इत्युक्ते आ पिपीलिकात् पिपीलिकाभ्यः तत्सर्वम् ततः मानवः गावः अनेके पशवः सर्वे प्राणिनः तथा पिपीलिकादयः कीटाः सर्वाः सृष्टाः भवन्ति विराट विराट इत्युक्ते विराट पुरुषः हिरण्यगर्भात् विराट पुरुषः अथवा विराट इत्युक्ते स्थूलदेह अभिमानवान् पुरुषः सः प्रथमसृष्टिः ततः मनुः नराः गावः कराः अश्वाः अश्वाः पक्षिणः पिपीलिका पर्यन्तं सर्वं ईश्वरः असृजत् इति वाजसनेयः इत्युक्ते ये वाजसेन शाखायाः अध्ययनं कुर्वन्ति ते वदन्ति इति वाजसनेयिनः वदन्ति एते सर्वे ब्रह्मणः ईश्वरात् एव जायन्ते इति अतः ईश्वरः जगत् सृष्टेः कारणम् अतः परमात्मा जगत्कर्ता परमात्मनः जगत् सृष्टृत्वं दशमश्लोके उक्तमस्ति तत् दृष्ट्वा तदेव अनुप्राविशत् ईश्वरेण इदं जगत् असृज्यत सृष्ट्वा किम् अभवत् ईश्वरः एव इदं शरीरं प्रवेश्य जीवः भवति ईश्वरः जैवं रूपान्तरं कृत्वा जैवम् इत्युक्ते जीवसम्बन्धी जैवं रूपान्तरम् अन्यत् रूपं कृत्वा विधाय देहे शरीरे प्राविशत् एतदेव उक्तमस्ति अनुप्राविश सृष्टि परमात्मा इदं शरीरं प्रविश्य जीवः भवति अतः अयं जीवः परमात्मनः न भिन्नः इति यः परमात्मा सः एव जीवरूपेण वर्तते सः एव शरीरं प्रविशति शरीरं प्रविश्य प्राणान् धरति अतः सः ईश्वरः परमात्मा जीवः एव किन्तु अज्ञानात् स्वरूपं विस्मृत्य संसारे सरति इति रूपान्तरं कृत्वा कः रूपान्तरं कृत्वा परमात्मा ईश्वरः एव अन्यरूपं विधाय देहे रूपान्तरं प्राविशत् प्रवेशं अकरोत् मया उक्तमस्ति द्वितीयश्लोकात् आरभ्य 13 श्लोकपर्यन्तं द्वैतस्य चर्चा भवति इदानीं 11तमश्लोके उक्तमस्ति जीवः कः इति जीवः सृज्यते जीवः कथम् ईश्वरः एव शरीरं प्रवेश्य जीवरूपेण वर्तते तदेव जीवसृष्टिः तदेव जीवः अस्मिन् श्लोके उक्तमस्ति जीवः इत्युक्ते कः यत् अधिष्ठानं चैतन्यम् अस्ति
यः लिङ्गदेहः इत्युक्ते सूक्ष्म देहः सूक्ष्मशरीरं सूक्ष्मशरीरे यत् चैतन्यं वर्तते चिदाभास चिच्छाया तेषां सङ्गः एव जीवः इति जीवस्वरूपम् उच्यते। जीवः कः इति पृच्छेत् जीवः कः चैतन्य सूक्ष्मशरीर चिदाभासानां सङ्गः समूहः एव जीवः। ईश्वरः सर्वान् पदार्थान् सृज्य मनुष्य शरीरमपि सृज्य विविधान् शरीरान् सृज्य शरीरं प्राविशत् जीवरूपेण। अतः जीवः कः इति पृच्छेत् चैतन्य सूक्ष्म शरीर चिदाभासानां सङ्गः एव जीवः। अतः परमात्मा जीवः अभवत् भवति। यः परमात्मा जगत्कारणं सः एव जीवशरीरं प्रविश्य जीवधारणं करोति। ईश्वरस्य जीवत्वे सति ईश्वरः जीवः ईश्वरः एव। अतः ईश्वरस्य जीवत्वे सति कथं तस्मिन् जीवः ईश्वरात् न भिन्नः तर्हि कथम् अज्ञान दुःखादयः ये धर्माः विरुद्धधर्माः कथं जीवे वर्तन्ते इति पृच्छेत् तस्य कारणम् उक्तम् अस्ति। कथं भवति या माया अस्ति सा माहेश्वरी तस्य शक्ति अस्ति निर्माण शक्ति अस्ति। पूर्वम् उक्तम् अस्ति ब्रह्म स्वयम् एव सृष्टिं स्रष्टुं न शक्नोति। अतः माया सहितं ब्रह्म एव सृष्टिकारणम्। अतः या शक्तिः अस्ति निर्माणशक्तिः सा शक्तिः मायायाः शक्तिः तस्य नाम माया माहेश्वरी इति। अस्याः मायाः अन्या शक्तिः अपि अस्ति सा मोघशक्तिः इति। द्वे शक्तिः स्तः निर्माणशक्तिः मोघशक्तिः। निर्माणशक्त्या जगत् सृष्टिः निर्माणशक्त्या जगत् सृष्टिः भवति। मोघशक्त्या किं भवति जीवं मोहयति। विद्यते मोघशक्तिश्च तं जीवं मोहयति असौ। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इति गीतायामपि उक्तम् अस्ति। यद्यपि जीवः परमात्मनः न भिन्नः परमात्मनि मोघः नास्ति संसारः नास्ति किन्तु जीवे अस्ति। जीवे अज्ञानादि दुःखानि सन्ति। ते तु विरुद्धधर्माः ईश्वर विरुद्धधर्माः। यद्यपि स्वरूपतः ईश्वरः परमात्मनः न भिन्नः तथापि परमात्मा ईश्वर विरुद्धधर्माः जीवे वर्तन्ते। कथं वर्तन्ते इति पृच्छेत् मायायाः मोघशक्त्या। मायायाः अन्या शक्तिः मोघशक्तिः अस्ति सा जीवं मोहयति। यः परमात्मा तं मोहयति। यः परमात्मा
सह जीवरूपेण वर्तते तं मोहयति, अतः जीवं मोहयति। मोहात् किं भवति? मोहः मोहात् अनीशतां प्राप्य मायायाः मोहनशक्तेः कारणात् किं भवति? जीवः विमूढः भवति। अनीशतां प्राप्य वपुषि शरीरे मग्नः भूत्वा शोचति। समाने वृक्षे पुरुषो निमग्नः अनीशया शोचति मुह्यमानः इति श्रुतिवाक्यम्। अतः शरीरम् एव अहम् इति कृत्वा जीवः अनेकविधं दुःखम् अनुभवति। अतः जीवः वपुषि वपुषि शरीरे मग्नः सन् शोचति, दुःखम् अनुभवति। ईश्वर सृष्टद्वैतम् इदमेव ईश्वर सृष्टद्वैतम् इदमेव ईश्वर सृष्टद्वैतम् सर्वं समासतः उक्तम् इति 13 श्लोकपर्यन्तम् ईश्वर सृष्टद्वैतम् उक्तम् अस्ति। ईश्वरेण सृष्टम् इदं जगत् उक्त्वा 14 श्लोकात् आरभ्य 31 श्लोकपर्यन्तं जीवसृष्टद्वैतम् उक्तम् अस्ति। जीवसृष्टद्वैतविषये बृहदारण्यक उपनिषदि सप्तानं ब्राह्मणम् इति एकं ब्राह्मणम् अस्ति। तत्र उक्तम् अस्ति यत् सप्तानानि मेधया तपसा कर्मणा अजनगिता। तत्र उक्तम् अस्ति जीवः अपि कर्ता भवति। जीवः कर्म करोति, उपासनामपि करोति। अतः जीवः एव कर्मणः उपासनायाः कर्ता। तयोः फलं भवति। कर्मणः फलम् अस्ति, उपासनायाः अपि कर्म फलम् अस्ति। अतः फलरूपेण इयं सृष्टिः जीवेन क्रियते। अतः जीवः सप्त अन्नानि कानि इति अग्रिमश्लोके उक्तम् अस्ति। जीवः सप्त अन्नानि सृष्टवान् असृजत्। जीवः तदेव जीवसृष्टम्। सप्त अन्नानि कानि? तत् उक्तम् अस्ति एकं मर्त्यानं द्वे देवान्ने चतुर्थकं पश्वन्नम् अन्यत् तृतीयम् आत्मार्थम् एव इति अन्नानां विनियोजनं भवति। जीवः मनुष्याणां भोगाय एकम् अन्नं सृष्टवान्, देवानां भोगाय अन्नद्वयम्, एवं त्रीणि अन्नानि जातानि। पशूनां भोगाय चतुर्थम् अन्नं सृष्टम्। यानि अन्नानि अवशिष्टानि तानि जीवस्य स्वस्य भोगाय सृष्टवान् इति आहत्य सप्त अन्नानि भवन्ति। तानि केन क्रियते, केन असृज्यत? जीवेन। कथं? कर्मणा, उपासनया। कर्म करोति, कर्मफलम् अस्ति। उपासनां करोति, उपासनायाः फलमपि अस्ति। तदेव अन्नरूपेण सप्तान्नं तदेव अन्नरूपेण वर्तते, फलरूपेण तदेव अन्नम् इति उच्यते। उक्त्वा अग्रिमश्लोके मर्त्यान्नादीनि कानि इति अत्र उक्तम् अस्ति। व्रीग्यादिकं दर्शपूर्णमासो क्षीरं तथा मनः वाक् प्राणश्च इति अन्नानां सप्तत्वम् अवगम्यताम्। व्रीहि यव
इत्यादि धान्यम् इत्यादि धान्यं जीवः जीवः जीवेन जीवः जीवः खादति जीवः खादन्ति तत् मर्त्यान्नं भवति। वैदिकाः किं करोति वैदिकाः किं कुर्वन्ति अमावास्यायां तथा पूर्णिमायां यज्ञं कुर्वन्ति वैदिकाः। तस्मिन् यज्ञे ते अविशाः देवाः तृप्यन्ति तदेव देवान्नम् इति अन्नद्वयम् इति द्वे देवान्ने। पशूनाम् अपि वत्साः प्रथमं क्षीरं पीत्वा जीवन्ति अतः क्षीरं पश्वान्नम्। वाक् प्राणः मनः वाक् प्राणः इति जीवस्य भोगसाधनानि भवन्ति ते अपि आत्मार्थं सृष्टानि अन्नानि ते अपि अन्नानि इति कृत्वा जीवस्य कारणत्वं कथं भवति इति उपपाद्यते अग्रिमश्लोके सप्तदशतम श्लोके। यद्यपि एते सर्वे एतानि सर्वाणि ईश्वरेण एव निर्मितानि तथापि तथापि जीवसृष्टानि इति उच्यते। कथं जीवः ज्ञानकर्मभ्यां काशीत्। यद्यपि पदार्था सर्वाणि वस्तूनि इदं जगत् ईश्वरेण सृष्टं तथापि जीवः जीवः ज्ञानकर्माभ्यां कर्मणाम् उपासनानां च कर्ता भूत्वा तयोः फलं यत् अस्ति तद् भोगम् अनुभवति जीवः। अतः व्रीह्यवादीनि भोग्यपदार्थानि कर्म उपासनाभ्याम् अतः जीवः व्रीह्यादीनां किं करोति अन्नभावं कृत्वा भुज्य खादन्ति भोगम् अनुभवन्ति अतः अन्नानि इति। अतः यत् जगत् वर्तते तत् ईश्वरकार्यम् ईश्वरदृष्ट्या जीवदृष्ट्या तत् भोग्यं भवति। अतः उक्तमस्ति जगत् ईशकार्यं जीवभोग्यम् इति द्वाभ्यां समन्वितं भवति द्वाभ्यां युक्तम् अस्ति इदं जगत्। ईश्वरकार्यत्वमपि अस्ति जीवभोग्यत्वम् अपि इति उभयमपि वर्तते जगति। कथं भवति इति दृष्टान्तरूपेण उक्तम् अस्ति। यथा यथा पितृजन्यायाः पुत्र्याः पित्रा सह सम्बन्धः अस्ति। कीदृशः सम्बन्धः जन्यत्वसम्बन्धः अस्ति। तस्याः भर्त्रा सह अपि सम्बन्धः अस्ति। कीदृशः सम्बन्धः भोग्यत्वसम्बन्धः। यद्यपि एका एव योषित् पित्रा सह जन्यत्वसम्बन्धः भर्त्रा सह भोग्यत्वसम्बन्धः यथा वर्तते तद्वत् एव इदं जगत् ईश्वरकार्यमपि भवति जीवभोग्यमपि भवति। इदं जगत् ईश्वर दृष्ट्या ईश्वरकार्यम् इत्युक्ते ईश्वरेण निर्मितं सृष्टम् इति। जीवदृष्ट्या इति जीवेन भोगं कर्तुं योग्यं भवति। अतः जीवसृष्टयोः जगत्सृष्टेः साधनं जीवसृष्टेः अग्रिमश्लोके उच्यते
ईश्वर संकल्पः एव ईश्वर संकल्पः एव साधनम् उत्पत्तेः साधनम् ईश्वरः संकल्पेन जगत्सृष्टिं करोति तदेव साधनं कारणम् इति मायावृत्त्यात्मकः ईश्वर संकल्पः साधनं कारणं हेतुः भवति जीवस्य जीवसंकल्पः भोग्यसाधनं भोगकारणं भवति मनोवृत्त्यात्मकः जीवसंकल्पः भोगसाधनं भवति ईश्वर मायावृत्त्यात्मकः ईश्वर संकल्पः मनोवृत्त्यात्मकः जीव संकल्पः ईश्वर संकल्पः साधनं कारणं भवति जनवित्युक्ते सृष्ट उत्पत्तौ जगतः उत्पत्तौ कारणं भवति ईश्वर संकल्पः भोगसाधनं भवति जीव संकल्पः ईदृशः मनोवृत्त्यात्मकः जीव संकल्पः जीवः मनोवृत्त्यात्मकः मनसि विद्यमानान् संस्कारान् आश्रित्य मनसि या वृत्तयः जायन्ते ते ते ताः वृत्तयः प्रवृत्तिं जनयन्ति जीवे अतः जीवः भोगम् अनुभवति कथमिति पृच्छेत् ईश्वर निर्मित मन्यादो वस्तुनि एकविधेसते भोक्तृवृत्तीनां भोक्तृवृत्ति नानात्वात् बहुधा इष्यते यथा अत्र दृष्टान्तरूपेण उच्यते यद्यपि ईश्वरेण इदं सृष्टम् एकम् एव ईश्वरेण सृष्टम् इदं जगत् एकमेव एकस्य वस्तुनः बुद्धिभेदात् नानाविधः भवति यद्यपि ईश्वर सृष्टे मन्यादौ एकविधे यद्यपि एकविधः भवति मनिः तथापि तस्मिन् पदार्थे भोक्तृवृत्ति नानात्वात् जीवानां भोक्तृधि इत्युक्ते जीवानां बुद्धिवृत्तीनां वैविध्यमस्ति विविधाः भवन्ति अतः बुद्धिभेदात् नानाविधः क्रियते एकस्मिन् मनो एव नानाविधा बुद्धयः सन्ति जीवानां कथम् एकं एकः मनिं लब्ध्वा हृष्यति अन्यः अलाभतः क्रुध्यति अन्यः विरक्तः न हृष्यति न कुप्यति मनिः तु एकः एव किन्तु त्रिविधः भोगः सम्भवति भोग्यवस्तुनः मनेः एकत्वे अपि त्रिविधः भोगः एकः तुष्यति अन्यः क्रुध्यति अन्यः विरक्तः भवति अतः भोग्यत्वं कारणं भोगभेदे भोग्यत्व कारणम् इति ज्ञातुं शक्यते यद्यपि एकः एव पदार्थः किन्तु तस्मिन् पदार्थे भोक्तृवृत्ति नानात्वात् बहुप्रकारकः इष्यते इति ईश्वरेण सृष्टम् इदं द्वैतं यद्यपि एकमेव किन्तु भोगभेदाः सन्ति प्रियः अप्रियः इति प्रियः अप्रियः उपेक्षः इति त्रिविधाः ईश्वर सृष्ट वस्तुस्वरूपे यद्यपि समानत्वम् अस्ति तथापि प्रियः अप्रियः उपेक्षः इत्यादि भेदेन भिद्यन्ते इत्यादि भेदेन
विद्यते जगत् तत्र कः कारणं कः हेतुः जीवः एव कारणम् यद्यपि ईश्वर सृष्टं रूपम् इदं जगत् साधारणं भवति तथापि जीवैः प्रियः अप्रियः उपेक्षः इति मणिगाः मणिगाः इत्युक्ते यथा यथा मनौ भोग्यभेदाः सन्ति जीवानां कृते प्रियः अप्रियः उपेक्षः इति आकारभेदाः इति भेदाः सन्ति भेदाः जीवेन निर्मिताः मणिः तु एकः एव मणिः तस्मिन् मनौ भेदाः निर्मिताः केन जीवेन अतः जीवः कारणं भवति द्वैतस्य अन्य उदाहरणमपि आचार्येण दत्तम् अस्ति योषित अस्ति किन्तु प्रतियोगिधिया सा भार्या स्नुषा अनान्दा याता माता च इति अनेकविधा भिद्यते एव स्वरूपतः न भिद्यते स्वरूपेण योषित न भिद्यते किन्तु भिद्यते अनेकदा भिद्यते प्रतियोगी दिया अनेकदा भिद्यते प्रतियोगिनां बुद्धेः भेदात् एकस्यां स्त्रियां बहुविधाः जाताः बहुविधाः जाताः सा एव जीवसृष्टिः अत्र आक्षेपः क्रियते कथं कथं भवति कथं ज्ञानानि कथं कथं एकस्मिन् वस्तुनि भिन्नत्व सृष्टिः भिन्नत्वं कथं भवति ज्ञानानि भिद्यन्ताम् किन्तु आकारः न भिद्यते योषित एका एव सा न भिद्यते इति ज्ञानानि भिद्यन्ताम् ज्ञानानि इति युक्ते स्त्रीविषयकानि मणि इत्यादीनि ज्ञानानि पर्सेप्शन्स् भिद्यन्ताम् किन्तु आकारः न भिद्यते एव कथं वक्तुं शक्यते अतः भोग कथं वक्तुं शक्यते भोगभेदाः इति भोगभेदाः तु वर्तन्ते किन्तु आकारः न विद्यते इति तत्र अस्माभिः उक्तम् अस्ति मांसमयी तु मांसमयी स्त्री तु एका एव किन्तु मनोमयी स्त्री यद्यपि अभेदः अस्ति मांसमय्या दृष्ट्या अभेदः अस्ति तथापि मनोदृष्ट्या भेदः अस्ति एव मांसमयी एका मनोमयी अनेकाः इति अतः मांसमयी योषित एका मनोमयी अन्या इति मांसमय्याः अभेदे अपि मनोमयी भिद्यते एव मनोमयी भिद्यते एव भ्रांति स्वप्न मनोराज्य स्मृतिषु मनोमयम् अत्रापि पुनः आक्षेपः क्रियते मांसमयी एका इति उच्यते मनोमयी विद्यते मांसमय्याः विद्यते इति किन्तु भ्रांति स्वप्न मनोराज्य स्मृतिषु इत्युक्ते भ्रमः स्वप्नावस्था मनोराज्य स्मृतिः इत्यादिषु अवस्थासु मनोमयं भवतु किन्तु जागृतावस्थायां तत्र प्रत्यक्षादि प्रमाणानि वर्तन्ते तत्र मेयस्य मनोमयता नास्ति चेत् इति आक्षेपः क्रियते तत्रापि अस्माभिः उक्तं बाढं सत्यमेव यत् त्वया उक्तं तत् सत्यमेव किन्तु मानेन प्रमाणेन
विषयाकृतिः भवति मानेन विषयाकृतिः जागृतावस्थायां प्रमाणस्य किं भवति प्रमेयेन विषयाकार प्रमा उत्पद्यते प्रमा कथम् उत्पद्यते इति आचार्यैः उक्तम् अस्ति संप्रदाये श्रीशंकराचार्यैः वार्तिककारैः इत्युक्ते सुरेश्वराचार्यैः सम्यक् तत्र निरूपितः अस्ति कथं दृष्टान्तेन उक्तम् अस्ति यथा मूषासिक्तं ताम्रं तन्निभं जायते तथा रूपादीन् व्याप्नुत तद्वत् चित्तमपि तन्निभं तद् आकारं दृश्यते यथा ताम्रं मूषायां सिक्तं ताम्रं तत् रूपं तत् समान आकारं प्राप्नोति तद्वत् रूपादि ज्ञानं यदा जायते तदा चित्तमपि इन्द्रियद्वारा बहिः गत्य निर्गत्य तत्पदार्थं व्याप्नोति व्याप्य तदाकारः चित्तस्य तदाकारः जायते बहिः विद्यमानः पदार्थः यादृशः भवति तादृशमेव आकारं चित्तमपि प्राप्नोति तदेव प्रमा इति उच्यते अतः मूषासिक्तं ताम्रं यथा मूषासिक्तं तरं तन्निभं जायते तथा चित्तमपि विषयानुसारं भवति चित्तं तद् आकारं प्राप्नोति अन्य उदाहरणमपि आचार्येण दत्तम् अस्ति लोके प्रकाशः आलोकः इत्युक्ते प्रकाशः यथा वा व्यञ्जकः आलोकः व्यङ्ग्यस्य इत्युक्ते प्रकाशस्य आकारतां प्राप्नुयात् तथा सर्वार्थव्यञ्जकत्वात् अर्थाकारा प्रदृश्यते इति अन्य उदाहरणमपि आचार्येण दत्तम् अस्ति उक्त्वा अग्रिमश्लोकः मुख्यश्लोकः तत्र उक्तम् अस्ति मातुः इत्युक्ते प्रमाता इत्युक्ते अंतःकरण विशिष्टं चैतन्यं प्रमाता सः एव जीवः इति अंतःकरणवृत्त्या विषयः ज्ञायते सा वृत्तिः अंतःकरणवृत्तिः एव प्रमाणं भवति अतः प्रमातुः जीवस्य सकाशात् किं भवति प्रमाणरूपाः जीवस्य सकाशात् वृत्तिः जायते सा जाता सा वृत्तिः घटादिविषयेण सम्बन्धः भवति एवं सम्बन्धे सति विषयस्य आकारः तमेव आकारं वृत्तिः अपि प्राप्नोति पदार्थमनुसृत्य वृत्तिः अपि आकारं प्राप्नोति एवं सति मृण्मयधी द्वौ स्तौ घटः स्तः यद्यपि भाग्ये एकः एव घटः अस्ति तथापि द्वौ घटौ स्तः एकः घटः मृण्मयः अन्यः घटः धीमयः इति युक्ते मनोमयः एकः घटः मृण्मयः घटः तत्तु मानमेयः प्रमाणेन मेयः धीमयः अस्ति तत्तु साक्षिभास्यः यथा पूर्वमुक्तमस्ति योषित एका सा मांसमयी मनोमयी इति विद्यते तद्वत् अत्रापि अन्य दृष्टान्तेन आचार्येण उक्तम् अस्ति यद्यपि घटः एकः एव तत्तु मृण्मय घटः तत्तु प्रमाणेन
चक्षुप्रमाणेन ज्ञातुं शक्यते। मृण्मयघटः धीमयघटः कथं भवति? तत्तु साक्षिभास्यः धीमयः बुद्धिमयः साक्षिभास्यः साक्षी चैतन्येन ज्ञेयः इति उक्त्वा अतः द्विविधे द्वैते इदानीं कः बन्धकारणं भवति? मृण्मयः मनोमयः इति घटविषये भेदः अस्ति। मांसमयी मनोमयी इति योषित विषये अपि भेदः अस्ति। मनोमयी भिद्यते मांसमय्याः, धीमयः घटः भिद्यते मृण्मय घटात्। अतः कः अतः द्वि अतः द्विविधे द्वैते सति कः बन्धकारणम् इति पृच्छेत् तत्तु ज्ञातुं शक्यते अन्वयव्यतिरेकाभ्याम्। अन्वयव्यतिरेकाभ्याम् धीमयः बन्धकृत् धीमयः बन्धकृत् भवति। अन्वयव्यतिरेकाभ्याम् अस्मिन् असति सुखदुःखे अस्मिन् सति धीमये धीमयी घटे अथवा धीमयी मनोमयी योषित सति सुखदुःखे स्तः तस्मिन् सति द्वयं न सुखदुःखे न इति अन्वयव्यतिरेकाभ्यां कः बन्धकारणमिति निर्णेतुं क्रियते आचार्येण। असत्यपि च भाग्यार्थे स्वप्नादौ बध्यते नरः। नरः स्वप्नादौ बध्यते यद्यपि भाग्यार्थः न सन्ति भाग्यार्थाः न सन्ति भाग्यार्थे असति नरः स्वप्नादौ बध्यते। किन्तु समाधि सुषुप्ति मूर्छासु अवस्थासु तासु अवस्थासु यद्यपि भाग्यार्थाः सन्ति तत्रापि न बध्यते एव। अतः अन्वयव्यतिरेकाभ्यां निश्चयरूपेण वक्तुं शक्यते धीमयः मनोमयः बन्धकारणम्। अन्य उदाहरणमपि आचार्येण दत्तम् अस्ति। पुत्रः अस्ति सः दूरदेशं गतः। तत्र दूरदेशं गतः तत्र दूरदेशं गत्वा तत्र जीवितः एव। किन्तु कोऽपि पुत्रस्य पितुः समीपम् आगत्य वदति भवतः पुत्रः मृतः इति मृषावार्तां वदति, श्रावयति। तं श्रुत्वा पिता किं करोति? पिता रोदिति। यद्यपि पुत्रः जीवति तथापि पिता पुत्रः मृतः इति चिन्तयित्वा दुःखम् अनुभवति, रोदिति। अतः पुत्रः तु वसति एव, जीवति एव, मांसमय पुरुषः अस्ति एव, किन्तु मांसमय पुत्रः अस्ति एव, मनोमयः पुत्रः मृतः भवति। अतः मनोमय प्रपञ्चः एव बन्धकारणम्। एतद्दृष्टान्तानुसारम् अग्रिमश्लोके अन्य विषयमपि उक्तम् अस्ति। यद्यपि पुत्रः दूरदेशं गत्वा तत्र मृतः भवति, किन्तु पिता तां वार्तां न जानाति। अतः किं करोति? अतः न रोदिति। यद्यपि पुत्रः मृतः तथापि पिता न रोदिति। मांसमय पुत्रः नास्ति, किन्तु मनोमय पुत्रः अस्ति। अतः अन्वयव्यतिरेकाभ्यां मनोमय विषयः एव बन्धकारणम् इति सिद्धं भवति। मनोमय विषयः एव बन्धकारणं भवति।
बाह्य वस्तु न बन्धकारणं मनोमय मनोमयः एव बन्धकारणम् इति 32तमश्लोकात् आरभ्य 37 श्लोकपर्यन्तं संसारस्य बन्धकारणं बन्धहेतुः उक्तम् अस्ति। अत्र अत्र एकः पूर्वपक्षी अपि अस्ति, विज्ञानवादी। सः अपेक्षितं करोति। तेन उक्तम् अस्ति, भाग्यविषयाणां भाग्यार्थवैयर्थ्यात् भाग्यविषयाणां प्रयोगः उपयोगः नास्ति। वैयर्थ्याः इत्युक्ते भाग्यविषयाः भवन्तु न भवन्तु, भाग्यविषयाः, किन्तु संसारकारणं तु मनोमयः। अतः भाग्यविषयाः न सन्ति इति विज्ञानवादिनः वदन्ति, बौद्धवादः। भाग्यविषयाणां भाग्यार्थवैयर्थ्यात् इत्युक्ते भाग्यविषयाणां व्यर्थायाः कारणात् भाग्यविषयाः न सन्ति इति विज्ञानवादिनः वदन्ति। किन्तु यदि भाग्यविषयाः न सन्ति, कथं मनोमयवृत्तयः सम्भवन्ति? न सम्भवन्ति। भाग्यविषयाः सन्ति, मनोमयविषयाः तु भाग्यानुसारी भवन्ति। अतः भाग्यपदार्थान् विना मनोमयवृत्तयः न सम्भवति। अतः भाग्यविषयः व्यर्थः इति न वक्तुं शक्यते। यत् विज्ञानवादिना उक्तमस्ति तत् वयं निराकुर्मः। भाग्यविषयः न व्यर्थः, भाग्यविषये वैयर्थ्यात् चेत् इति आक्षेपं कृत्वा यत् विज्ञानवादिनः वदन्ति भाग्यविषयाः व्यर्थाः, न तु न व्यर्थाः, भाग्यविषयानुसारम् एव मनोवृत्तयः भवन्ति। अतः भाग्यविषयाः न व्यर्थाः। यदि भाग्यविषयाः न सन्ति, विषयाः न सन्ति, असत्येव सत्यम् इति विज्ञानवादिनः तं स्वं पक्षं निरूपयन्ति। अतः एव वयं न स्वीकुर्मः। अतः अस्माभिः उक्तम् अस्ति, न भाग्यविषयाः सन्ति एव, मनोविषयाः तु भाग्यविषयानुसारं भवन्ति इति। अथवा वैयर्थ्यम् अस्तु, भाग्यप्रपञ्चस्य अस्माभिः उक्तं भाग्यप्रपञ्चस्य निष्फलत्वं। वैयर्थ्यमस्तु, भाग्यवस्तुनः वैयर्थ्यमस्तु, तथापि भाग्यं वारयितुं न ईष्महे। भाग्यविषयाः यद्यपि वैयर्थ्याः इत्युक्ते भाग्यविषयाणां निष्फलत्वम् अस्ति, भवतु। भाग्यविषयैः यद्यपि किमपि प्रयोजनं नास्ति, भवतु, किन्तु भाग्यविषयाः न सन्ति इति कथं वक्तुं शक्यते? प्रत्यक्षादि प्रमाणैः भाग्यविषयस्य ज्ञानं भवति एव। अतः भाग्यविषयस्य ज्ञानं यदा भवति तथा न सन्ति इति, तत् भाग्यविषयाणां निवारणं मारयितुं निषेधं कर्तुम् अस्माभिः न शक्यते। अतः प्रत्यक्षादि प्रमाणानि प्रयोजनं न अपेक्षन्ते। यद्यपि मानानि इत्युक्ते प्रमाणानि, प्रत्यक्षादि प्रमाणानि प्रयोजनफलं न अपेक्षन्ते, तथापि भाग्यविषयाः सन्ति एव। यद्यपि भाग्यविषयस्य सत्ता न प्रयोजन अधीना, तथापि अस्तित्वं प्रमाणेन सिद्ध्यति एव। अतः प्रयोजन अभावमात्रेण
प्रत्यक्षादि प्रमाणैः सिद्धस्य भाग्यविषयस्य अभावः कथं प्रसज्येत न इति। इत्युक्ते ईश्वरसृष्टद्वैतम् अस्ति एव, तत्तु न बन्धकारणं, धीमयसृष्टिः एव बन्धकारणम्। अतः धीमय मनोमय सृष्टिः, मनोमय प्रपञ्चः एव बन्धकारणं। तस्य निवृत्तेः किं करणीयम् इति एव चिन्तनीयम्, न तु ईश्वर सृष्टेः निराकरणं। तत्तु कर्तुं न शक्यते, न वारयितुम् ईष्महे इति उक्तम् अस्ति। 38तम श्लोकादारभ्य अन्तिमश्लोकपर्यन्तं जीवसृष्टद्वैत त्यागस्य चर्चा क्रियते। तत् आगामि कक्षायां पश्यामः। जीवसृष्टद्वैतं द्विधं भवति, शास्त्रीयम् अशास्त्रीयम् इति। अशास्त्रीयमपि बन्धकारणं, शास्त्रीयमपि बन्धकारणम्, अशास्त्रीयमपि बन्धकारणं। शास्त्रीयद्वैतमपि हेयं, शास्त्रीयमपि हेयं। शास्त्रीयद्वैतं कदा कथं ज्ञेयम् इति अपि उक्तम् अस्ति। अशास्त्रीयद्वैतं तत्तु कतिविधं भवति, तस्य त्यागः कथं कर्तव्यः इति अपि आचार्येण विस्तारेण 38 श्लोकतः उक्तम् अस्ति। तत् अग्रिमकक्षायां पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवाद जी। धन्यवाद शरण जी। If you remember the context, what we have discussed, you will remember, you understand what is. Otherwise, nothing will understand. So, Could understand ji. what we discussed, what the topics, you remember all this sequentially, the step by step, then you will understand the entire what we discussed. We Anyway. have our notes also, no? Very good. Also, yeah. That also. So That's easy very to good. follow. Shloka itself, I'm just giving the Anvaya of the Shloka and try to elaborate on, do something on that. I didn't prepare anything special, just something, the Tika and the Shloka. Okay, so you know, if you know means, then it's very good. Some Paryaya Padam we use, and taking the support of Tika and a little explanation on that. That's simple. The same thing, nothing new. Okay, Dhanyavada. Dhanyavad. Yes, we could understand now, ji. That's the main. Yes, so 38 onwards, you will see next class. Dhanyavada. Dhanyawad ji.